मूकपञ्चशती कटाक्षशतकम्। मन्दस्मितैर्धवलिता मणिकुण्डलांशु सम्पर्कलोहितरुचिस्त्वदपाङ्गधारा कामाक्षि मल्लिकुसुमैणवपल्लवैश्च नीलोत्पलैश्च रचितेव विभाति माला। कामाक्षि शीतलकृपारसनिर्घराम्भा सम्पर्कपक्ष्मलरुचिस्त्वदपाङ्गमाला। गोभिः सदा पुररिपोरभिलक्ष्यमाणा दूर्वा कदम्बकविडम्बनमातनोति। हृत्पङ्कजं मम विकासयतु प्रमुष्णः उल्लासमुत्पलरुचैस्तमसान्निरोधा। दोषानुषङ्गजडतां जगतां धुनानः कामाक्षि वीक्षणविलासदिनोदयस्ते। चक्षुर्विमोहयति चन्द्रविभूषणस्य कामाक्षि तावककटाक्षतमः प्ररोहः। प्रत्यङ्मुखं तु नयनं स्तिमितं मुनीनां प्राकाश्यमेव नयतीति परं विचित्रम्। कामाक्षि वीक्षणरुचायुधि निर्जितन्ते नीलोत्पलं निरवशेषगताभिमानम्। अगत्य तत्परिसरं श्रवणावतंसा व्याजेन नूनमभयार्धनमातनोति। आश्चर्यमम्बमधुनाभ्युदयावलम्बः कामाक्षि चञ्चलनिरीक्षणविभ्रमस्ते। धैर्यं विधूय तनुते हृदि रागबन्धं शम्भोस्तदेव विपरीततया मुनीनाम्। जन्तोः सकृत्प्रणमतो जगदीड्यताञ्च तेजस्विताञ्च निशिताञ्च मतिं सभायां। कामाक्षि माक्षिकझरीमिव वैखरीं च लक्ष्मीं च प्रक्ष्मलयति क्षणवीक्षणन्ते। कादम्बिनी किमयतेन जलानुषङ्गं भृङ्गावळी किमुररीकुरुतेन पद्मं। किं वा कलिन्दतनया सहतेन गङ्गां कामाक्षि निश्चयपदं न तवाक्षि लक्ष्मीः। काकोलपावकतृणीकरणेऽपि दक्षं कामाक्षि बालकसुधाकरशेखरस्य अत्यन्तशीतलतमोऽप्यनुपारतन्ते चित्तं विमोहयति चित्रमयं कटाक्षः। कार्पण्यपूररसवर्धितमम्बमोहा कन्दोद्गतं भवमयं विषपादपन्ने। तुङ्गं छिनत्तु तुहिनाद्रिसुते भवत्याः काञ्चीपुरेश्वरि कटाक्षकुठारधारा। कामाक्षि घोरभवरोगचिकित्सनार्थम् अभ्यर्थ्य देशिककटाक्षभिषक्प्रसादात्। तत्रापि देवि लभते सुकृती कदाचित् अत्यन्तदुर्लभमपाङ्गमहौषधन्ते। कामाक्षि देशिककृपाङ्कुरमाश्रयन्तो नानातपोनियमनाशितपाशबन्धाः वासालयं तव कटाक्षममुं महन्तो लब्ध्वा सुखं समधियो विचरन्ति लोके। साकूतसंलपितसंहृदमुग्धहासं व्रीडानुरागसहचारि विलोचनन्ते। कामाक्षि कामपरिपन्थिनि मारवीरा साम्राज्यविभ्रमदशां प्रकटीकरोति। कामाक्षि विभ्रमबलैकनिधिर्विधाय भ्रूवल्लिचापकुटिलीकृतिमेव चित्रं। स्वाधीनतां तव निनाय शशाङ्कमौले रङ्गार्थराज्यसुखलाभमपाङ्गवीरः। कामाकुरैकनिलयस्तव दृष्टिपातः कामाक्षि भक्तमनसां प्रददाति कामान्।
रागान्वितः स्वयमपि प्रकटीकरोति वैराग्यमेव कथमेष महामुनीनाम् कालाम्बुवाहनिवहैः कलहायते ते कामाक्षि कालिममदेन सदा कटाक्षः चित्रं तथापि नितराममुमेव दृष्ट्वा सोत्कण्ठ एव रमते किल नीलकण्ठः कामाक्षि मन्मथरिपुं प्रतिमारतापा मोहान्धकारजलदागमनेन नृत्यन् दुष्कर्म कञ्चुकिकुलं कबलीकरोतु व्यामिश्रमे च करुचिस्त्वदपाङ्गकेकी कामाक्षि मन्मथरिपोरवलोकनेषु कान्तं पयोजमिव तावकमक्षिपातं प्रेमागमो दिवसवद्विकचीकरोति लज्जाभरो रजनिवन्मुकुलीकरोति मुङ्को विरिञ्चति परं पुरुषः कुरूपः कन्दर्पतित्रिदशराजति किं पचानः कामाक्षि केवलमुपक्रमकाल एव लीलातरङ्गितकटाक्षरुचः क्षणन्ते नीलालकामधुकरन्ति मनोज्ञनासा मुक्तारुचः प्रकटकन्दभिसाङ्कुरन्ति कारुण्यमम्बमकरन्दति कामकोटी मन्ये ततः कमलमेव विलोचनन्ते आकाङ्क्षमाणफलदानविचक्षणायाः कामाक्षि तावककटाक्षककामधेनोः सम्पर्क एव कथमम्ब विमुक्तपाशा बन्धास्फुटं तनुभृतः पशुतां त्यजन्ति संसारघर्मपरितापजुषान्नराणां कामाक्षि शीतलतराणि तवेक्षितानि चन्द्रातपन्ति घनचन्दनकर्दमन्ति मुक्ता गुणन्ति हिमवारिनिषेचनन्ति प्रेमाम्बुराशि सततस्नपितानि चित्रं कामाक्षि तावककटाक्षनिरीक्षणानि सन्धुक्षयन्ति मुहुर्दिनराशिरीत्या मारद्रुहा मनसि मन्मथचित्रभानुम् हरे श्रीनिवास।